ओम यत्पुरुषेण हविषा देवा यज्ञमतन्वता असन्तो अस्यासीदाज्यं ग्रीष्मयुग्मशरद्धभिः अमरगोलोश्रुतमदीक्षार्थं मायामधुस्पृशो मधुपर्णं तदेताभ्यां तत्पादाब्जमधुव्रतः श्री अनघादेवी समेता श्री अनघस्वामिने नमो नमः मधुपर्णं समर्पयामि प्रेरितौ भक्तप्रपञ्चे कृतवर्षकौ पञ्चामृतैस्तौ समयाम्यनघामृतात्मकौ श्री अनघादेवी समेता श्री अनघस्वामिने नमो नमः पञ्चामृत स्नानं समर्पयामि ओम सप्तास्यासत्परिधयः त्रिसप्तसविधकृताः देवायत्यज्ञन्तन्पानाः अबद्धन् पुरुषं पशुं मातृतीर्थात् पद्मतीर्थात् सर्वतीर्थादनेकतः समानीतैः श्रीनलोकैः स्नपयाम्यनघामुभौ श्री अनघादेवी समेता श्री अनघस्वामिने नमो नमः शुद्धोदक स्नानं समर्पयामि ओम तैयज्ञं बर्हिषि प्रोक्षन् पुरुषञ्जातमग्रतः तेन देवायजन्त साध्राशयश्चये मङ्गलेति सूक्ष्मे चित्रचित्रदशाञ्चिते श्री अनघादेवी समेता श्री अनघस्वामिने नमो नमः वस्त्रं समर्पयामि ओम तस्मात् यज्ञान् सर्वतः सम्प्रदं पुरुषराज्यं पशोवस्ताश्चं देवायज्ञान् आरण्यान् ग्राम्याश्चरे उपवीतं पवित्रं च सहजन्यप्रजापतेः समर्पितं मया शुद्धमनघौ प्रतिमुञ्चनम् श्री अनघादेवी समेता श्री अनघस्वामिने नमो नमः उपवीतं समर्पयामि ओम तस्मात् यज्ञान् सर्वतः ऋतस्सावायज्ञिरे छन्दानं सुयज्ञिरे तस्मात् यजस्तस्मात् जायतात् इदं कर्तुं सत्यं तेन विस्यामकानकौ मुखयोर्नके दुर्याम्लसर्पानाक्षि सन्निभे श्री अनघादेवी समेता श्री अनघस्वामिने नमो नमः श्रीगन्धान् धारयामि गन्धोपरि अलङ्करणार्थं कुङ्कुमम् अक्षतांश्च समर्पयामि मङ्गलद्रव्याणि आर्द्रां परिद्रां पदयोः परलोके श्रीमन्मसीमि सिद्धोरन्ते पये मङ्गलप्रदे श्री अनघादेव्यै नमः नानाविध मङ्गलद्रव्याणि समर्पयामि आभरणं शीर्षे कण्ठे बाहुयुक्ते मणिबन्धद्वये तथा विविधाक्षमालास्ते भूषार्थं कल्पये तथा पालाकुलीयगणकाञ्चीमाङ्गल्यहारकान् तद्गणन्नासिकाभूषान् ताणङ्के ते तदेन श्री अनघा
समर्पयामि पुष्पं ॐ तस्मादश्वानलायन्त एकेचो भयानः रामो हतिर्निरे तस्मात् जातालावयः तत्कालोत्थपुष्पमुखमालाभिरणगानगौ आपादशीर्षं सम्भूष्य पुष्पैः समर्चये श्री अनघादेवी समेत श्री अनघस्वामिने नमो नमः पुष्पाणि समर्पयामि कुङ्कुमपूजा देवीर्वामनघे भद्रे सर्वमङ्गलमङ्गले लसत्कुङ्कुमचूर्णेन पूजयामि प्रसीद मे श्री अनघादेव्यै नमः कुङ्कुमपूजा समर्पयामि స్వామి వారికి అంకపూజ జరుగుతుంది. అందరూ కూడా మనసులో ప్రార్థన చేసుకుంటూ ప్రధానంగా దేవత మీరు కూడా మీ దగ్గర ఉన్న శ్రీ నరహదేవ నమః పూజయామి